गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनम्। ॐ श्रीमहागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवत्। ॐ श्रीमहासरस्वत्यै नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ ममाग्ने वर्चो विहवेश्वस्तु भजन्त्वेन्धानास्तनुवं पुषेम मह्यन्नमन्तां प्रदिशश्च तस्रस्त्वयाध्यक्षेण पृतनाजयेम। मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः। ममान्तरिक्षमुरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन्। मयि देवा द्रविणमाजन्तां मय्याशीरस्तु मयि देवहूतिः। दैव्याहोतारावनिषन्त पूर्वेरिष्टास्यामतनुवा सुवीराः। मह्यं यजन्तु मम यानि हव्यागूतिः सत्या मनसो मे अस्तु। येनो मानिगां कतमच्छनाहं विश्वे देवासो अधिवोचता मे। देवी षडुर्वीरुरुणः कृणोत विश्वे देवास इह वीरयध्वम्। माहास्महि प्रजया मातनूभिर्मारथामद्विषते सोमराजन्। अग्निर्मन्युं प्रतिनुदन् पुरस्ताददब्धो गोपाः परिपाहि नस्त्वम्। प्रत्यञ्चो जन्तु निगुतः पुनस्ते मैषां चित्तं प्रबुधा विनेशत्। धाता धातॄणां भुवनस्य यस्पतिर्देवगुं सवितारमभिमातिशाहम्। इमं यज्ञमश्विनोभा बृहस्पतिर्देवाः पान्तु यजमानं न्यर्थात्। उरुव्यचानो महिषः शर्वयगुं सदस्मिन् हवे पुरुहूतः पुरुक्षु। स नः प्रजायै हर्यश्वमृडयेन्द्रमानो रीरिषोमापरादाः। येनः सपत्ना अपते भवन्तीन्द्राग्निभ्यामवबाधामहेतान्। वसवो रुद्रा आदित्या उपरि स्पृशं मोग्रञ्चेत्तारमधिराजवक्रन्। अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनजिदश्वजिद्यः। इमन्नो यज्ञं विहवेजुषस्वास्य कुर्मो हरिवो मेदिनन्त्वा। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। Finally, I prayed to Lord Sri Rama to bless this entire humanity with good health, wealth and peace. Sarve jana sukhino bhavantu. Tat Sat Sri Sita Ramachandra Charanaravindarpanamastu.